वेभ्यो नमो नमः। मम नाम निकुञ्जत्रिपाठी। अहम् उत्तराखण्डसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्रिविभागस्य छात्राध्यापकः अस्मि। अद्य वयं शिक्षणमूल्याङ्कन इत्यर्थम् अधिकम् आकलनस्य विषयस्य अन्तर्गतं मार्किङ्ग्, ग्रेडिङ्ग् च करणस्य भेदं ज्ञास्यामः। मार्किङ्ग् ग्रेडिङ्गस्य च भेदः इत्यस्य प्रस्तावना वयं ज्ञास्यामः। मूल्याङ्कनस्य भिन्नाः पद्धतयः द्वौ प्रमुखौ प्रणाल्याः अस्ति। मार्किङ्ग्, ग्रेडिङ्गानि च स्तः, ये छात्राणाम् उपलब्धीनां मापनार्थं स्वीक्रियन्ते। मार्किङ्ग् व्यवस्थायां छात्राणाम् उत्तराणाम् आधारेण संख्यात्मक मार्किङ्गानि प्रदत्तानि भवन्ति, ये तेषां कार्यप्रदर्शनस्य सटीकतां प्रतिबिम्बयन्ति। यद्यपि ग्रेडिङ्ग् प्रणाल्यां छात्राणां कार्यप्रदर्शनं विभिन्नेषु वर्गेषु वर्गीकृतं भवति, उदाहरणार्थम् ABC इत्यादिषु, यत् तेषाम् अनिवार्यं प्रदर्शनं सूचयति। तेन मार्किङ्गस्य परिचयः। मार्किङ्गम् एकः मूल्याङ्कनव्यवस्था अस्ति, यत् परीक्षायां वा कार्ये वा छात्रेण कृतानाम् उत्तराणां मूल्याङ्कनं तथा च मार्किङ्ग् रूपेण मार्किङ्गीकरणं च भवति। अस्मिन् उत्तराणां गुणवत्तायाः सम्यक् अथवा विकृत उत्तरस्य इत्यादिषु व्याकरणस्य प्रस्तुतिः इत्यादीनाम् आधारेण मार्किङ्ग् दीयन्ते। तस्य उदाहरणार्थं यदि गणितपरीक्षायां 100 अङ्काः सन्ति तथा च एकः छात्रः विभिन्नप्रश्नेषु प्रदर्शनस्य आधारेण कुलं 87 अङ्कं प्राप्नोति, तर्हि तत् चिह्नितं भविष्यति। प्राप्तम् अङ्कः तस्य 100तः 87 प्राप्तवान्। एतेन ज्ञायते यत् छात्रः कुलं 87% अङ्कं प्राप्तवान्। तेन ग्रेडिङ्गस्य परिचयः। ग्रेडिङ्ग् इत्यस्य अर्थः अस्ति यत् छात्राणां कृते दत्ताङ्कानाम् आधारेण छात्राणां कृते ग्रेडः भवति। अस्मिन् संख्यात्मक ग्रेडिङ्गानि एकस्मिन् निश्चिते वर्गे, उदाहरणार्थम् ABC इत्यादि स्वप्रदर्शनस्य आधारेण दीयते। अस्मिन् ग्रेड् संख्यात्मक चिह्नानां स्थाने निर्धारितसीमायाः अनुसारं ग्रेड् पत्राणि प्रदत्तानि भवन्ति, येन छात्राणाम् उपरि दबावः न्यूनीकरोति। एतस्य येन कार्यप्रदर्शनस्य अवगमनं सुकरं भवति वा। यदि कश्चन छात्रः, उदाहरणार्थं यदि कश्चन छात्रः परीक्षायां 78 अङ्कं प्राप्नोति तथा च ग्रेड् प्रणाल्यानां निम्नलिखितरूपेण भवति इत्यस्य भवन्तः दृष्टवान्। तेन मार्किङ्गस्य विशेषतः। मार्किङ्गस्य विशेषतायां प्रथमः संख्यात्मक आकलनं। छात्राणाम् उत्तराणाम् आधारेण कतिपयानि अङ्काः दीयन्ते, यथा 100तः मध्ये 78 अङ्काः तेन प्राप्तवान्। द्वितीया सटीकता। तस्य एषा व्यवस्था छात्राणां कार्यप्रदर्शने सूक्ष्मभेदं स्पष्टतया प्रतिबिम्बयन्ति। तेन तुलनात्मकता इत्यस्य मूल्याङ्कनमपि। तेन छात्राणां तुलना सुलभा भवति, येन योग्यतासूचीं कर्तुं शक्यते। तेन विस्तृतमूल्याङ्कनं। प्रत्येकस्य प्रश्नस्य कृते निर्धारितचिह्नानि सन्ति, येन विषयस्य गहनतमं जाँचं भवति। तेन पारदर्शिता। छात्राः स्पष्टतया द्रष्टुं शक्नुवन्ति यत् ते कति चिह्नानि मार्किङ्गस्य प्राप्तवन्तः येषु प्रश्नाः सन्ति। तेन ग्रेडिङ्गस्य विशेषतः। ग्रेडिङ्गः विशेषता किं? वर्णनात्मक मूल्याङ्कनं। छात्राणां कृते संख्यात्मकचिह्नानां स्थाने ग्रेड्, उदाहरणार्थम् A1, B2, C1 इत्यादीनां दीयते। ये एकम् अङ्कधीय परिधिनां प्रतिबिम्बयन्ति। तेन द्वितीया तनाव कमी, तनावस्य न्यूनताम्। श्रेणी
चिह्नदबावस्य स्थाने छात्रेषु मानसिकतनावं न्यूनीकरोति। तेन तृतीया प्रतियोगितायां सन्तुलनं छात्राणां मध्ये अत्यधिकं तुलना न्यूना भवति, स्वस्थं वातावरणं जनयति। तेन चतुर्थं समूह आधारित आकलनम्। एषा प्रणाली छात्रान् ग्रेड् समूहेषु विभजति, येन शिक्षकाणां कृते समग्रप्रदर्शनस्य अवगमनं सुलभं भवति। तेन पञ्चमः सकारात्मक शिक्षणदृष्टिकोणः, सकारात्मक मनोवृत्ति। छात्राः ग्रेडस्य अनुसारं रहस्य उन्नतिं कर्तुं प्रेरितं भवति। तेन मार्किङ्गस्य लाभः हानिं च किं भवति एतस्य ज्ञास्यामः। सर्वप्रथमं लाभः सटीकमूल्याङ्कनं। छात्राणां कार्यप्रदर्शनस्य स्पष्टं सटीकं च मूल्याङ्कनं सम्भवति। तेन प्रतिस्पर्धायां बढ़ावा इत्यादीनां दीयते। उच्चचिह्नानां स्कोरस्य भावना छात्रान् परिश्रमं कर्तुं प्रेरयति। तेन तस्य हानिः अपि अस्ति। किं हानिः? अत्यधिक मानसिक दबावः। छात्राणां संख्यायां तनावः अस्ति, येन तेषां मानसिक स्वास्थ्यं प्रभावितं कर्तुं शक्यते। एतेन शिक्षणस्य स्थाने अङ्कानाम् उपरि बलं दत्तं। छात्राः केवलम् उत्तरं चिह्नानि आनेतुम् एवं ध्यानं ददाति। तेन ग्रेडिङ्गस्य लाभः हानिमपि भवति। तेन लाभः वयं ज्ञास्यामः। मानसिकतनावस्य न्यूनीकरणं। छात्राः चिह्नानां विषये चिन्तां न कुर्वन्ति, येन तेषाम् आत्मविश्वासः वर्धते। एतेन स्वस्थं प्रतियोगितां प्रोत्साहयन्तु। ग्रेडिङ्ग् छात्रेषु परस्परं तुलनां न्यूनीकरोति, यत् ईर्ष्यायाः तनावस्य च न्यूनीकरणं करोति। तेन इत्यस्य हानिः अपि भवति। किं हानिः? न्यूनतम सटीकता। ग्रेडिङ्ग् प्रणाल्याः अङ्क आधारितमूल्याङ्कनस्य अपेक्षया न्यूनसटीकता भवति। ग्रेड् रूप्यकाणि निश्चितपरिधिषु सन्ति। शिक्षणस्य रुचिः अभावः अपि अस्ति। तेन केचन छात्राः केवलं ग्रेडं सुधारयितुम् अध्ययनं कुर्वन्ति इति। तेन तस्य मुख्य अन्तरम् अपि भवति। यस्य विशेषता यदा प्रगति तस्य मार्किङ्गस्य प्रगतिः सङ्ख्यात्मकः, तेन ग्रेडिङ्गस्य वर्णात्मकः अस्ति। तेन स्पष्टतया किमस्ति? तस्य मार्किङ्गस्य अधिका स्पष्टता अस्ति। तेन ग्रेडिङ्ग् सीमित स्पष्टता अस्ति। तनावस्तरः, तेन तनावस्तरः अधिकमस्ति मार्किङ्गेन। तेन ग्रेडिङ्गस्य न्यूनतनावस्तरः अस्ति। तुलनायाः सुविधा। तेन किं तुलना अस्ति? छात्रस्य तुलना। एवं मार्किङ्गेन आसान प्रक्रिया अस्ति, तेन ग्रेडिङ्ग् मध्ये कठिन प्रक्रिया अस्ति। तेन किं प्रेरणा ददात्मः? स्पर्धात्मक मार्किङ्ग् प्रेरणा ददतः। तेन ग्रेडिङ्ग् किं प्रेरणा दत्तः? सहयोगी प्रेरणा इति। तेन मार्किङ्ग् ग्रेडिङ्गस्य प्रयोगः। मार्किङ्गस्य प्रयोगः किं? पारम्परिक एवं विशिष्टपरीक्षाप्रणाल्यां यदा छात्राणां परीक्षायां स्पष्टानां सटीकानां च चिह्नानां मूल्याङ्कनं कर्तव्यं भवति। व्यक्तिगत एवं विस्तारितमूल्याङ्कनं, यत्र प्रत्येकं प्रश्नस्य उत्तरं सूक्ष्मतया प्रदर्शितं च भवति, यथा संशोधने, परियोजनायां, परीक्षायां वा। ग्रेडिङ्गस्य प्रयोगः किं? शिक्षायाः आरम्भिकस्तरस्य लघुबालानां वा किशोरीयछात्राणां वा कृते यत्र कठोरस्पर्धा परिहारस्य आवश्यकता वर्तते, यथा सकारात्मक प्रेरणार्थं, यत्र ग्रेडिङ्ग् छात्राणां प्रयत्नार्थं छात्राणां सम्मानं करोति इति। तेन नवीनशिक्षानीत्यां दृष्टिकोणः किं भवति? नवीनशिक्षानीतिः चिह्नस्य मार्किङ्गस्य तथा ग्रेडिङ्गस्य प्रणालीनां सामञ्जस्यपूर्ण उपयोगे केन्द्रीभूता अस्ति। यदा छात्राणां सटीक प्रदर्शनं विश्लेषणं च आवश्यकं भवति, तदा चिह्नस्य उपयोगः NEP मध्ये भविष्यति, यथा प्रतिस्पर्धात्मकपरीक्षाः मानकीकरणं च। तत्सह ग्रेडिङ्ग् व्यवस्थायाः उपयोगः अधिकलचीलतया
भविष्यति, येन छात्राणां कृते स्वस्य सृजनशीलतां समीक्षात्मकं चिन्तनं च प्रदर्शयितुम् अवसरः भविष्यति इति। इत्यस्य प्रकारेण इति विषयस्य निष्कर्षः अस्ति वा वयं ज्ञास्यामः। उभौ अपि प्रणाल्याः स्वस्थाने उपयुक्तौ भवतः। यदा सटीकताविश्लेषणं च आवश्यकं भवति तदा मार्किङ्ग् प्रणाल्याः उपयोगः करणीयः, तदा तु ग्रेडिङ्ग् प्रणाली तदा स्वीक्रियताम्। यदा समग्रप्रदर्शनं मानसिकस्वास्थ्यं सृजनशीलता च महत्त्वं दीयते। न्यूनशिक्षानीत्या उभयप्रणालीनां सन्तुलितप्रयोगस्य समर्थनं कृतं, येन छात्राणां समग्रविकासः सम्भवं भवितुम् अर्हति इति। धन्यवादः।